दशकं 92 वेदैः सर्वाणि कर्माणि अफलपरतया वर्णितानीति बुद्ध्वा तानि त्वय्यर्पितान्येव हि समनुचरन् यानि नैष्कर्म्यमीश मा भूद्वेदैर्निषिद्धे कुहचिदपि मनः कर्म वाचां प्रवृत्तिः दुर्वर्जं चेदवाप्तं तदपि खलु भवति अर्पये चित्प्रकाशे यस्त्वन्यः कर्मयोगः तव भजनमयस्तत्र चाभीष्टमूर्तिं हृद्यां सत्त्वैकरूपां दृशति हृदि मृदे क्वापि वा भावयित्वा पुष्पैर्गन्धैर्निवेद्यैः अपि च विरचितैः शक्तितो भक्तिपूतैः नित्यं वर्यां सपर्यां विदददयि विभो त्वत्प्रसादं भजेयम् स्त्रीशूद्राः त्वत्कथादिश्रवणविरहिताः आसतां ते दयार्हाः त्वत्पादासन्नयातान् द्विजकुलजनुषो हन्तशोचाम्यशान्तान् प्रीत्यर्थं ते यजन्तो बहुकथितमपि त्वाम् अनाकर्णयन्तो दृप्ता विद्याभिजात्यैः किमु न विदधते तादृशं मा कृता मां पापोऽयं कृष्णरामेत्यभिलपति निजं गूहितुं दुश्चरित्रं निर्लज्जस्यास्य वाचा बहुतरकथनीयानि मे विघ्नितानि भ्राता मे वन्द्यशीलो भजति किल सदा विष्णुमित्थं बुधांस्ते निन्दन्ति उच्चैर्हसन्ति त्वयि निहितमतीन् तादृशं मा कृता मां श्वेतच्छायं कृते त्वां मुनिवरवपुषं प्रीणयन्ते तपोभिः त्रेतायां सृक्सृवाद्यङ्कितमरुणतनुं यज्ञरूपं यजन्ते सेवन्ते तन्त्रमार्गैः विलसदरिगदं द्वापरे श्यामलाङ्गं नीलं सङ्कीर्तनाद्यैः इह कलिसमये मानुषास्त्वां भजन्ते सोऽयं कालेयकालो जयति मुररिपो यत्र सङ्कीर्तनाद्यैः निर्यत्नैरेव मार्गैः अखिलधनचिरात् त्वत्प्रसादं भजन्ते जातास्त्रेता कृतादौ अपि हि किल कलौ सम्भवं कामयन्ते दैवा तत्रैव जातान् विषयविषरसैः मा विभो वञ्चयास्मान् भक्तास्तावत् कलौ स्युः द्रमिळभुवि ततो भूरिशस्तत्र चोचैः कावेरीं ताम्रपर्णीमनु किल कृतमालाञ्च पुण्यां प्रतीचीं हा मामप्येतदन्तर्भवमपि च विभो किञ्चिदञ्चद्रसं त्वयि आशापाशैर्निबध्य भ्रमयन भगवन् पूरय त्वन्निषेवां दृष्ट्वा धर्मद्रुहं तं कलिमपकरुणं प्राङ्महीक्षित्परीक्षित हन्तुं व्याकृष्टखड्गोऽपि न विनिहतवान् सारवेदी गुणांशात् त्वत्सेवाद्याशु सिद्ध्येद् असधिघन तथा त्वत्परे चैष भीरुः यत्तु प्रागेव रोगादिभिरपहरते तत्र हा शिक्षयैनं गङ्गा गीता च गायत्री अपि च तुलसिका गोपिका चन्दनं तत् सालग्रामाभिपूजा परपुरुष तत एकादशी नामवर्णाः एतानि अष्टाप्ययज्ञान्ययि कलिसमये त्वत्प्रसादप्रवृद्ध्या क्षिप्रं मुक्तिप्रदानीत्यभिददुरुषयः तेषु मां सज्जयेताः देवर्षीणां पितॄणाम् अपि न पुनरुणे किङ्करो वासभूमन् योऽसौ सर्वात्मना त्वां शरणमुपगतः सर्वकृत्यानि हित्वा
तस्योत्पन्नं विकर्मापि अखिलम् अपनुदस्येव चित्तस्थितस्त्वं तन्मे पापोततापान् पवनपुरपते रुन्धि भक्तिं प्रणीयाः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।